वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य मार्गशीर्ष बहुल एकादश्याः सोमवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य डिसेंबर नवदशतम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचकः अंबालं पार्थसारथिः, वार्ता संपादकः सामलमोहनः। अद्यतन वार्ताः। स्पेन देशस्य वालेंसिया नगरे संचालितानां FIH नेशन्स कप हॉकी क्रीडा स्पर्धानां फाइनल क्रीडायां भारतस्य महिला हॉकी क्रीडागणः ह्यः स्पेन क्रीडागणेन सह क्रीडित्वा जित्वा कप साधितवान्। भारतस्य प्रधानी श्रीमान् नरेंद्र मोदी महोदयः ह्यः मेघालय राज्यस्य शिल्लांग नगरे विविध नूतन प्रकल्पानां शंकुस्थापनं कृत्वा भाषणं कुर्वन् ईशान्य भारते भ्रष्टाचारः, अशान्तिः, राजनैतिक विवक्षा इत्यादीन् अवरोधान् अधिगम्य बीजेपी सर्वकारः सीमा प्रदेशान् वृद्धिं करोति इत्येवं सूचितवान्। भारतस्य रक्षणमंत्री राजनाथ सिंह महोदयः ह्यः मुंबई नगरे शत्रु क्षिपणि विध्वंसक युद्धनौकां INS मर्मुगोवां नौकादलाय समर्पितवान्। अस्मिन् कार्यक्रमे सैनिकाधिकारिणः गोवा राज्यपालः PS श्रीधरन पिल्लई महोदयः, गोवा मुख्यमंत्री प्रमोद सावंत महोदयः च भागं गृहीतवन्तः। अद्य गोवा विमुक्त दिवसोत्सवः वर्तते। भारतस्य स्वतंत्रतायाः प्राप्तेः 13 वर्षाणाम् अनन्तरं अर्थात् 161-900-1100 वर्षस्य डिसेंबर 19 दिनांके गोवा राज्यं पोर्चुगीस पालनात् विमुक्तिं प्राप्य भारते सम्मिलितम् अभवत्। अस्य राज्यस्य विमुक्तये राष्ट्रीय स्वयंसेवक संघस्य शताधिकाः स्वयंसेवकाः प्रमुख पात्रं ऊढवन्तः, तेषु केचन प्राणत्यागम् अपि कृतवन्तः आसन्निति। देहल्यां अग्रिकल्चर ग्रुप संस्थायाः द्वारा संचालितस्य 13 अग्रिकल्चर लीडरशिप कॉन्क्लेव 20-22 कार्यक्रमस्य पॉलिसी लीडरशिप विभागे कृषि विधानानां अनुपालने आंध्र प्रदेशस्य कृषि शाखा ह्यः विशेष पुरस्कारं प्राप्तवती। तेलंगाणायाः कोमुरवेल्ली पुण्यक्षेत्रे संचालिते श्री मल्लिकार्जुन स्वामिनः कल्याण महोत्सव कार्यक्रमे ह्यः मंत्री हरीश राव महोदयः, मंत्री तलसानी श्रीनिवास यादव महोदयः च भागं गृहीत्वा सर्वकारस्य पक्षतः स्वामिने कौशेय वस्त्राणि स्वर्ण किरीटं च समर्पितवन्तौ। तेलंगाणायाः संस्कृत भारती नल्लगोंड नगरस्य वेंकटेश्वर देवालये ह्यः दश दिवसीयं संस्कृत संभाषण शिबिरं प्रारब्धवती। अस्मिन् प्रारंभोत्सवे कार्यक्रमे प्रांत कार्यदर्शी उमेश त्रिवेदी महोदयः, विभाग संयोजकः नारबोयिन शिव महोदयः च भागं गृहीतवन्तौ। अस्य मासस्य 18 दिनांकात् 27 दिनांकं यावत् संचाल्यमानं एतत् शिबिरं लक्ष्मी नरसम्मा महोदया निर्वहति इति वार्ताः। अद्यतनं सुभाषितं। यथा मधुसमाधत्ते रक्षन् पुष्पाणि षट्पदः तद्वर्थान् मनुष्येभ्यः आदद्यात विहिंसया। भावः, यथा भ्रमरः पुष्पाणि रक्षन् ततः मधु स्वीकरोति तथा एव राजा हिंसां विना प्रजाभ्यः कररूपस्य अर्धस्य संग्रहणं कुर्यात् इति।